मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। इदानीं हल् सन्धि प्रकरणम् आरभते। हल् सन्धि प्रकरणं नाम यदि अज्वर्णयोः मध्ये सन्धिः भवति चेत् सः अत्सन्धिः इति कथ्यते। यदा तु हल् वर्णयोः मध्ये सन्धिः भवति चेत् हल् सन्धि प्रकरणम् इति कथ्यते। एवं तथा च इदानीं हल् सन्धि प्रकरणम् आरभते। प्रथमं सूत्रं वर्तते स्तोः श्चुनाश्चुः इति। स्तोः श्चुनाश्चुः त्रिपदात्मकं सूत्रं वर्तते। अत्र स्तोः श्चुनाश्चुः इत्यत्र तावत् स्तोः इत्यस्य विग्रहवाक्यम् एवं वर्तते स च तुश्च एतयोः समाहारः स्तुः। एतयोः समाहारः स्तुम् इति वा वदतु। एवम् अर्थात् अत्र समाहारद्वन्द्वः कृतः वर्तते, परन्तु स्तु इत्येव भवति, स्तुम् इति न, स्तु इति। स च तुश्च स्तु इति विसर्गः नास्ति तत्र। एवं स्तु इति भवति। इदानीं मधु इति शब्दः ज्ञातवान् वा भवान्? मधु शब्दः, मधु इति शब्दस्य पञ्चमी एकवचनं किं भवति? षष्ठी वा पञ्चमी वा एकवचनं किं रूपं भवति? कस्य मधुरूपस्य मधुशब्दस्य मधुशब्दस्य पञ्चमी मधुनः। वेरी गुड्। मधुनः इति भवति। तथा च अत्रापि षष्ठी एकवचनं नाम किं भवितव्यं? स्तुनः इति भवितव्यं, स्तुनः इति। परन्तु सूत्रे स्तोः इत्युक्तवन्तः, स्तोः इति। तत् कथं समीचीनं भवति? यदि पुल्लिङ्गः भवति चेत् तदा नास्ति अस्माकं क्लेशः। परन्तु पुल्लिङ्गः कदा भवति? पुल्लिङ्गे स्तुशब्दः कदा भवति इत्युक्ते तत्र यदि वयम् इतरेतरद्वन्द्वस्य आश्रयणं कुर्मः, अर्थात् द्वन्द्वसमासस्य आश्रयणं कुर्मः चेत् स च तुश्च स्तौ इति रूपं भवति, स्तू इति रूपं भवति। स च तुश्च तुश्च स्तू इति। शम्भुः शम्भू इतिवत्, गुरुः गुरु इतिवत्, ऊ इति द्विवचनं भवति खलु। तथा च द्विवचनं यदि भवति चेत् तर्हि किं स्यात्? शम्भोः इतिवत् स्तुवोः इति स्यात्। परन्तु तत्र स्तोः इति एकवचने वर्तते। तत् कथं साधु भवति इति चेत् तत्र वक्ति भोः अत्र समाहारद्वन्द्वो वा आश्रयतु अथवा इतरेतरद्वन्द्वो वा आश्रयतु, द्वन्द्वं वा आश्रयतु। तत्र यदि समाहारद्वन्द्वस्य आश्रयणं कुर्मः तदा सौत्रं पुंस्त्वम् इति वदामः। आर्षप्रयोगः, अर्थात् यद्यपि तत्र एकवचने एव, अर्थात् समाहारद्वन्द्वे सति स्तु इति भवति, स्तुनः इति भवितव्यं, परन्तु समाहारद्वन्द्वे कृते अपि आर्षप्रयोगः वर्तते पुल्लिङ्गः इति कृत्वा तत् साधु इति मन्तव्यम् इत्यभिप्रायः। एवमेव ष्टुना इत्यत्रापि एवमेव चिन्तनीयं। ष्चुना इति, स्तोः ष्चुना इति, तत्रापि कथमित्युक्ते श च चुश्च श्चु इति नपुंसके भवति। एतयोः समाहारः श्चु इति, श्चु इति भवति। तेन ष्चुना इति, तत्र पुल्लिङ्गो वा भवतु नपुंसकलिङ्गो वा भवतु, तृतीयाविभक्तौ नास्ति भेदः तत्र। एवमेव श्चुः इत्यत्रापि शुश्च चुश्च एतयोः समाहारः इति यदि कुर्मः तर्हि श्चु इति भवति। पुल्लिङ्गः आगतः तत्र आर्षप्रयोगः इति मन्तव्यम्। एवम् अभिप्रायः।
तथा च अस्य सूत्रस्य अयमभिप्रायः अर्थः एवं वर्तते। स तु इत्युक्ते तु इत्यत्र उकारः अनुबन्धलोपः भवति, अनुबन्धः। तथा च अनुबन्धलोपे सति तु इत्यत्र उकारस्य लोपे सति किं करोति, उदित् इति तत्र पूर्वमेव उक्तं वर्तते, अणुदित् सवर्णस्य च अप्रत्ययः इत्यत्र उकारः इत् यस्य सः, तथा च उदित् भवति चेत् सः सवर्णस्य संज्ञा भवति इति। अर्थात् तु इत्युक्ते त त ध ध न इत्येतेषां वर्णानां संग्रहः भवति इत्यभिप्रायः। तथा च एवम् अभिप्राये सति तदा किं भवति, तु इत्युक्ते तत्र स्तोः इत्यत्र सकारः वर्तते, तु इत्युक्ते तवर्गः इत्यभिप्रायः। तथा च एवम् अर्थः लब्धः, सकार तवर्गयोः। एवं श्चुना इति वर्तते, शकार चवर्गाभ्यां योगे इति। श्चुना इत्यत्र तावत् सहयुक्ते अप्रदाने इति सूत्रेण तृतीया आगता वर्तते। सः इति पदस्य अभावेपि तत्र तृतीया भवति इति व्याख्याने उक्तवन्तः। तथा च तेषां योगे इति तावत् अध्याहारः कर्तव्यः। अध्याहारेण लब्धः वर्तते योगे इति। तथा च सकार तवर्गयोः शकार चवर्गाभ्यां योगे शकार चवर्गौ स्तः। शकार श्चुः इत्युक्तत्वात् शकार चवर्गौ एव भवतः इत्यभिप्रायः। तथा च इदानीम् अत्र कश्चन प्रश्नः, भोः अत्र पश्यतु, स्तोः इति वर्तते, श्चुना इति वर्तते, श्चुः इति वर्तते। तत्र किं तत्र स्थानिकः, एवं निमित्तं किम्, एवं विधेयं किम् इत्युक्ते, स्तोः इति तावत् स्थानी वर्तते, श्चुना इति तावत् निमित्तं वर्तते, श्चुः इति तावत् विधेयं वर्तते, अर्थात् आदेशः सः। श्चुः इति आदेशः, आदेशवाक्यं वर्तते। तत्र स्तोः श्चुनाश्चुः इति सूत्रे यथासङ्ख्यमनुदेशः समानाम् इति सूत्रं श्रुतवान् इति मन्ये। यथासङ्ख्यमनुदेशः समानाम् इति। समसम्बन्धी विधिः यथासङ्ख्यं स्यात्, अर्थात् यत्र स्थानी यथासङ्ख्यम्, एवं निमित्तं यथासङ्ख्यम्, एवं विधेयमपि आदेशः अपि यथासङ्ख्यं वर्तते चेत् तदा समसम्बन्धी भवति इति। अर्थात् सकारस्य शकारे परे शकारः आदेशः, एवं तकारस्य तकारे परे चकारे परे चकार आदेशः इत्येवं रीत्या समसम्बन्धी भवति इति खलु वक्तव्यम्। परन्तु अत्र सूत्रे समसम्बन्धी अर्थात् यथासङ्ख्यमनुदेशः समानाम् इति सूत्रस्य विवक्षां न कृतवन्तः। कुत्र इत्युक्ते अत्र तावत् सूत्रे यद्यपि वर्तते, परन्तु तत्र स्थानि आदेशयोः एव यथासङ्ख्यं विवक्षितं, स्थानि आदेशयोः एव, न तु स्थानि निमित्तयोः यथासङ्ख्यम् अत्र न विवक्षितं वर्तते। स्थानि निमित्तयोः तत् कथं ज्ञायते इति, तत् कथं ज्ञायते इत्युक्ते तत् कथं ज्ञायते इति अनन्तरं वदामः। इदानीम् अपरः प्रश्नः अपि विद्यते। अपरः प्रश्नः अपि कः इत्युक्ते, पश्यतु, इदानीम् अत्र एवं यथा इको यणचि इत्युक्ते इकः स्थाने यण् स्यात् अचिपरे इति व्याख्यानं क्रियते, तद्वत् अत्रापि सकारस्य शकारे परे शकारः स्यात्, तवर्गस्य चवर्गे परे चवर्गः आदेशः इति यः परे अर्थात् निमित्तं परे वर्तव्यं, स्थानी पूर्वं वर्तव्यं, प्राक् भवितव्यम् इति नास्ति नियमः इति। तदपि कथं ज्ञायते इति चेत् उत्तरसूत्रात् ज्ञायते इत्यभिप्रायः। तत् कथम् इति पश्यतु। अग्रिमसूत्रं वर्तते शात् इति सूत्रं वर्तते। शात् इति सूत्रं
शात् इति सूत्रे तावत् किं वक्ति शात् परस्य तवर्गस्य श्चुत्वं न स्यात् इति शात् परस्य तवर्गस्य श्चुत्वं न स्यात् अर्थात् इदं सूत्रं किमर्थम् उक्तवान् यदि पूर्वसूत्रे तावत् स्तोः श्चुनाश्चुः इत्यत्र सकारतवर्गयोः परे यदि चवर्गः भवति तदा एव श्चुः भवति चवर्गः शकारचवर्गौ भवतः इति यदि विवक्षा वर्तते चेत् तर्हि इदं सूत्रं व्यर्थमेव कुतः इत्युक्ते शात् इत्यत्र किं वक्ति शकारात् परस्य तवर्गस्य श्चुत्वं न भवति परन्तु पूर्वसूत्रे किम् उक्तवन्तः इदानीं भवता स्तवर्गस्य परे यदि शकारः भवति चेत् तदा श्चुत्वं भवति इति परन्तु अत्र दृष्टान्तं पश्यतु तत्र उदाहरणं पश्यतु विष्णः प्रश्नः इति वर्तते शात् इत्यस्य विष्णः इत्यत्र शकारात् परे तवर्गः वर्तते परन्तु तवर्गः पूर्वं भवितव्यम् अनन्तरं तवर्गस्य प्राग्वर्तनम् आवश्यकं परन्तु अत्र परे वर्तते इति कृत्वा पूर्वसूत्रेण न भवति तथापि अयं निषेधः कृतः वर्तते सः निषेधः व्यर्थः एव भवति व्यर्थं सत् कञ्चिदर्थं ज्ञापयति किं ज्ञापयति इत्युक्ते अत्र पूर्वसूत्रे तावत् पूर्वसूत्रे स्थानी पूर्वं प्राग् भवितव्यः निमित्तं परे भवितव्यम् इति नास्ति नियमः इति ज्ञापयति एवमेव यथासङ्ख्यम् इत्यपि स्थानी निमित्तयोः यथासङ्ख्यविवक्षा अपि नास्ति इति ज्ञायते अनेन सूत्रेण तत् कथम् इत्युक्ते यदि यथासङ्ख्यं स्यात् तदा किं स्यात् तदा विष्णः इत्यत्र पूर्वसूत्रात् श्चुत्वमेव न स्यात् कुतः सकारस्य शकारे परे एव भवति अत्र तु शकारस्य न तालव्य नकारः वर्तते तत्र यथासङ्ख्यस्य प्राप्तिरेव नास्ति तथा च अत्रापि निषेधः कृतः अनेन ज्ञायते तत्र स्थानि निमित्तयोः तावत् परस्परं यथासङ्ख्यविवक्षा नास्ति इति ज्ञायते तथा च तत्र न भवति एवञ्च अस्य उदाहरणं भवति पश्यतु हरिस् शेते इति हरिस् इत्यत्र हरिः इत्यत्र विसर्गः भवति चेत् विसर्जनीयस्य सः इति सत्वं भवति तदा हरिस् शेते इत्यवस्थायां हरिस् इत्यत्र सकारः वर्तते तदा शकारस्य योगे तत्र सकारस्य शकारः आगच्छति हरिष्येते इति एवमेव रामस् चिनोति अत्र पश्यतु सकारस्य शकार एव नास्ति परे चवर्गः वर्तते तथा च चकारस्य सत्त्वेपि श्चुत्वं भवति रामस् चिनोति इत्यत्र रामश्चिनोति इति परन्तु अत्र स्थानि आदेशयोः तावत् यथासङ्ख्यविवक्षा वर्तते स्थानि वर्तते सकारः एवं आदेशः वर्तते श्चुः शकारचवर्गौ तथा च तत्र सकारस्य शकार एव आदेशः भवति तकारस्य चकार एव आदेशः भवति एवं क्रमेण यथासङ्ख्यं तत्र विवक्षितं वर्तते परन्तु निमित्तस्थान्योः तावत् यथासङ्ख्यविवक्षा नास्ति एवम् अभिप्रायः एवमेव सत् चित् इत्यस्ति सत् चित् तत्रापि तकारस्य तवर्गस्य चवर्गेण साकं योगः वर्तते इति कृत्वा तत्र चवर्गः आदेशः भवति सच्चित् इति रूपं भवति एवमेव शार्ङ्गिन् जया इति शार्ङ्गिन् तालव्यनकारः वर्तते तवर्गस्य जय इत्यत्र चवर्गेण योगात् तत्रापि किं भवति तालव्य ञकारः आदेशः आगत्य शार्ङ्गिञ्जया इति रूपं सिद्ध्यति इत्यभिप्रायः एवमेव अग्रिमसूत्रं शात् इत्यस्ति शात् इति सूत्रं तावत् तत्रापि शात् परस्य तवर्गस्य चुत्वं न स्यात् इति शकारेण परे यदि तवर्गः भवति चेत् तदा चुत्वं न भवति विष्णः प्रश्नः उदाहरणं स्पष्टं वर्तते
एवम् अनन्तरं सूत्रं वर्तते ष्टुनाष्टुः इति। अत्र पूर्वसूत्रेण स्तोः इति सूत्रेण स्तोश्चुनाष्टुः इत्यनेन सूत्रेण स्तोः इत्यनुवर्तते। तथा च अत्रापि पूर्ववदेव विग्रहवाक्यादिकं व्याख्यानं कर्तव्यं। पूर्ववदेव अत्र सौत्रं पुंस्त्वम् इत्यादि अत्रापि एवमेव व्याख्यानं कर्तव्यं भवति। तथा च अत्र सूत्रे अयमभिप्रायः स्तोः ष्टुना योगे ष्टुः स्यात् इति। स्तोः सकारतवर्गयोः षकारटवर्गाभ्यां योगे षकारटवर्गौ स्तः इति। षकारटवर्गौ स्तः इति भवति। एवम् अवगतं वा? अवगतं खलु? तथा च अत्रापि एवमेव पूर्ववदेव अर्थात् स्थानिनिमित्तयोः यथासङ्ख्यविवक्षा नास्ति, अपि तु स्थानि आदेशयोः यथासङ्ख्यविवक्षा वर्तते। एवमेव अत्र पूर्वसूत्रे व्याख्यानं यथा कृतं वर्तते तद्वदेव अत्र स्थानिनिमित्तयोः अर्थात् स्थानी पूर्वं भवितव्यं, निमित्तम् अनन्तरं भवितव्यं, परे भवितव्यम् इति नियमः नास्ति इति। भवतु नाम पूर्वं तावत् तज्ज्ञापकं सूत्रमासीत्, तद्वत् अत्रापि किं वर्तते इति चेत् अत्रापि अग्रे वक्ष्यमाणसूत्रमेव वर्तते। तत् कथं नपदान्ताट्टोरनाम् इत्यस्ति। तत्र किं वक्ति? पदान्तात् टवर्गात् परस्य अनामः स्तोः ष्टुः न स्यात् इति। पदान्तात् टवर्गात्, यदि टवर्गात् परे सकारतवर्गौ भवतः तदा अनेन सूत्रेण अर्थात् ष्टुनाष्टुः इति सूत्रेण ष्टुत्वं न भवति चेत् अनेन सूत्रेण निषेधः किमर्थं क्रियते? निषेधस्य आवश्यकता नास्ति, परन्तु निषेधः कृतः वर्तते। निषेधः तथा च निषेधः कृतः वर्तते इति कृत्वा अनेन ज्ञायते अत्र स्थानी पूर्वं भवितव्यं, निमित्तं परे भवितव्यम् इति नियमः नास्ति इति ज्ञायते। एवमेव अत्र स्थानी एवं निमित्तयोः तत्र कः यथासङ्ख्यविवक्षा अपि नास्ति इति ज्ञायते। तत् कथं? तत्र दृष्टान्तं पश्यतु। तत्र 96 इत्यस्ति। 96 इत्यत्र षट् इत्यत्र तावत् टवर्गः वर्तते, 90 इत्यत्र नकारः वर्तते। तत्र यद्यपि ष्टुत्वं न भवत्येव, तथापि तत्र निषेधः कृतः इति चेत् 96 न, तस्य उदाहरणं भवति ईट्टे इति। ईट्टे वा षट् सन्तः इति। षट् सन्तः इत्यत्र टवर्गस्य सकारे परे यदि तत्र ष्टुत्वं न भवति चेत् तत्र निषेधः किमर्थं कृतः अनेन ज्ञायते तत्र यथासङ्ख्यविवक्षा नास्ति। अतः यथासङ्ख्यविवक्षायाः अभावे अपि तत्र स्यात्, तत्र ष्टुत्वं स्यात्, तन्निवारणार्थम् इदं सूत्रम् उक्तं वर्तते इति ज्ञातव्यम् इत्यभिप्रायः। एवम् अवगतं वा? भवतु। एतावदलं श्वः अग्रे कुर्मः। भवतु। व्यासाय भवनाशाय शेषाय गुणराशय शुद्धाय शुद्धविद्यामन्थाय च नमो नमः। तपस्वाध्याय शुश्रूषाय कृष्णपूजार्थं विश्वेशमिष्टतुमन्दे प्रविराचित्रवर्तिनम्। हरे नमः।